गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत षष्ठ स्कंधे अथ एकादशो अध्यायः। श्रीशुकोवाच। त एवं संसतो धर्मं वचः पत्युर्चेतसा नैवागृह्णन् भयत्रस्ताः पलायन् परानृप विसीर्यमाणां प्रतनाम् असुरीमसुरर्षभः कालानुकूलैस्त्रिदशैः काल्यमानां नाथवत् दृष्ट्वातप्यत संक्रुद्ध इन्द्रशत्रुर्मर्षितः तान्निवार्योजसा राजन् निर्भत्सेर्मुवाचः किं वा उच्चरितैर्मातुर्धावद्भिः पृष्ठतो हतैः नहि भीतबधः श्लाघ्यो न स्वर्ग्यः सूरमानिनां यदि वः प्रधने श्रद्धा सारम्भा क्षुल्लका हृदि अग्रे तिष्ठत मात्रं मे न चेत् ग्राम्य सुखे स्पृहा एवं सुरगणान् क्रुद्धो भीषयन् वपुषा रिपून् व्यनदत् सुमहाप्राणो येन लोका विचेतसः तेन देवगणाः सर्वे वृत्रविस्फोटनेन वै निपेतुर्मूर्छिता भूमौ यथैवाशनिना हताः ममर्दपद्भ्यां सुरसैन्यमातुरं निमीलिताक्षं रणरङ्गदुर्मदः गां कम्पयुन्निद्यत शूल ओजसा नालम्बनं यूथपतिर्यथोन्मदः विलोक्य तं वज्रधरोऽत्यमर्षितः स्वशत्रवेभिर्द्रवते महागदां चिक्षेपतामापपतिं सुदुःसह्यं जग्राह वामेन करेण लीलया स इन्द्रशत्रुः कुपितो भृशं तया महेन्द्रवाहं गदयोग्रविक्रमः जघान कुम्भस्थल उन्नदन् रथे तत्कर्म सर्वे सम्पूजयन् नृप ऐरावतो वृत्रगदाभिमृष्टो विघूर्णितो द्रिहिकुलिशाहतो यथा अपाशरद्भिन्नमुखः सहेन्द्रो मुञ्चन् श्रक सप्तधनुर्भृशार्तः न सन्बाहाय विषण्णचेतसे प्रायुङ्क्त भूयः स गदां महात्मा इन्द्रो मृतस्यन्दिकराभिमर्शं वीतव्यथक्षतबाहोवतस्थे सतं नृपेन्द्राहवकाम्यया रिपुं वज्रायुधं भ्रातृहरणं विलोक्ये स्मरंश्च तत्कर्म नृशंसमंहा शोकेन मोहेन हर्षं जगाद। वृत्र उवाच। दिष्टया भवान् मे संवस्थितो रिपु यो ब्रह्महा गुरुहा भ्रातृहा च दृष्ट्यान्रणोद्याहं सत्तं त्वया मच्छूलनिर्भिन्नद्रसधृतादिशाच्चिरात् यो नोऽग्रजस्यात्मविदो द्विजाते गुरोर्पापस्य च दीक्षितस्य विसृभ्य खड्गेन शिरांशि पशुरिवा करुणः स्वर्गकामः हृषीदया कीर्तिभिरुजितं त्वां स्वकर्मणा पुरुषादैश्च गर्ह्यं कृच्छ्रेण मच्छूलविभिन्नदेहं स्पृष्टवहने शमदन्ति गृध्राः अन्येनुत ये त्वेह नृशं समज्ञा ये ह्युद्यतास्त्राः प्रहरन्ति मह्यं
तैर्भूतनाथान् सगणान् निशात् त्रिशूलनिर्भिन्नगलैर्यजामि अथो हरे मे कुलशेन वीर हर्ता प्रमथ्यैव शिरो यदीह तत्रानृणो भूतबलिं विधाय मनस्विनां पादरजः प्रपत्से शूरेश कस्मान्हीनोऽसि वज्रं पुरः स्थिते वैरिणीमय्यमोघं मां संशयिष्ठानगदेव वज्रं स्यान्निष्फलं कृपणार्थेव याञ्चा नन्वेष वज्रस्तौशकृतेजसा हरिर्दधीचेस्तपसा तच्च तेजितः तेनैव शत्रुं जहि विष्णुयन्त्रितो यतो हरिर्विजयः श्रीगुणास्ततः अहं समाधाय मनो यथाह सङ्कर्षणस्तच्चरणारविन्दे त्वद्वज्ररंहो लुलित ग्राम्य पाशो गतिं मुनिर्याम्य पवेद्धलोकेः पुंसां किलैकान्तधियां स्वकानां याः सम्पदो दिवि भूमौ रसायां नराति यद्द्वेष उद्वेग आधिर्मदः कलिर्व्यसनं सम्प्रयासः त्रैवर्गिकायाश विघातमश्मत् पतिर्विधत्ते पुरुषस्य शक्र ततोऽनुमेयो भगवत्प्रसादो यो दुर्लभो किञ्चन गोचरोऽन्यैः अहं हरे तव पादैकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेताशु पतिर्गुणास्ते गुणितवाक् कर्म करोतु कायः न नाकपृष्ठं न चापारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिर्पुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातुपक्षायुमातरं खगाः स्तन्यं यथा वत्सतराः क्षुधार्ताः प्रियं प्रिये वे विश्रुतं विषण्णा मनोरविन्दाक्ष दिदक्षते त्वां ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मजदारगेः त्वशाशक्तचित्तस्य न नाथ भूयात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठे स्कन्धे वृत्रश्चेन्द्रोपदेशो नाम 11 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 12 अध्यायः। ऋषिरुवाच एवं जिहारसुरनृपदेहमाजौ मृत्युम्बरं विजयान्मन्यमानः शूलं प्रगृह्याभ्यपतत् सुरेन्द्रं यथा महापुरुषं कैटभोप्सु ततो युगान्ताग्निकठोरजिह्वम् आविद्य शूलं तरसा सुरेन्द्रः क्षिप्त्वा महेन्द्राय विनद्य वीरो हतोऽसि पापेति रुषा जगाद खा आपतत् तद्विचलद्ग्रहोल्कव न निरीक्ष्य दुष्प्रेक्ष्यं जात विक्लवः वज्रेण वज्रे शतपर्वणाच्छिनद् भुजं च तस्योरगराजभोगम् छिन्नैकबाहुः परिघेण वृत्रः संरब्ध आसाद्य गृहीत वज्रं हनौ तताडेन्द्रमथामरेभं वज्रं च हस्तान्यपतन्मघोनः वृत्रस्य कर्मातिमहाद्भुतं तत् सुरासुराश्चारणसिद्धसङ्घाः अपूजयंस्तत्पुरुहूतसङ्कटं निरीक्ष्य हाहेति विचुक्रुशुर्भृशम् इन्द्रो न वज्रं जगृहे विलज्जितश्च्युतम् अच्युतं स्वहस्तादरिसन्निधौ पुनः तमाह वृत्रो हरआत् वज्रो जहि स्वशत्रुं न विषादकालः युयुत्सतां कुत्रचिदाततायिनां जयः सदैकत्र न वै परात्मनां विनैकमुत्पत्ति
स्थितिलय स्थितीश्वरं सर्वज्ञमाद्यं पुरुषं सनातनं लोकाः सपाला यस्ये श्वसन्ति विवसावशे द्विजा इव शिचावद्धाः सकाल इह कारणम् ओजः सहो बलं प्राणम् अमृतं मृत्युमेव च तमज्ञाय जनो हेतुम् आत्मानं मन्यते जडं यथा दारुमयी नारी यथा यन्त्रमयो मृगः एवं भूतानि मघवन्नि स्वतन्त्राणि विद्धि भो पुरुषः प्रकृतिर्व्यक्तमात्मा भूतेन्द्रियाशयाः शक्नुवन्त्यस्य सर्गादौ न विना यदनुग्रहात् अविद्वानेवमात्मानं मन्यते निसमीश्वरं भूतैः सृजति भूतानि ग्रसते तानि तैः स्वयम् आयुः श्रेः कीर्तिरैश्वर्यम् आशिषः पुरुषस्य याः भवन्ते विहितत्काले यथा निच्छोर्विपर्ययाः तस्माद् कीर्तियशोर्जयापजययोरपि समः स्यात् सुखदुःखाभ्यां मृत्युजीवितयोस्तथा सत्त्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः तत्र साक्षिणमात्मानं यो वेद न स बध्यते पश्य मां निर्जितं शक्र वक्रायुधभुजं रथे घटमानं यथा शक्ति तव प्राणजिहीर्षया प्राणग्लहो अयं समर इक्ष्वक्षो वाहनासनः अत्र न ज्ञायते मुष्य जयो मुष्य पराजयः। श्री शुक उवाच इन्द्रो वृत्रवचः श्रुत्वा गतालीकं पूजयत् गृहीतवज्रः प्रशंस्तमाः गतविस्मयः। इंद्र उवाच अहो दानवसिद्धोऽसि यस्य ते मतिरीदृशी भक्तः सर्वात्मनात्मानं सुहृदं जगदीश्वरं भवान् तोर्षीन् मायां वै वैष्णवीन् जनमोहिनीं यद्विहायाशुरं भावं महापुरुषतां गतः खल्विदं महदाश्चर्यं यद् रजः प्रकृतेस्तौ वासुदेवे भगवती सत्त्वात्मनि दृढा मतिः यस्य भक्तिर्भगवती हरौ निःश्रेयसेश्वरे विक्रीडितोऽमृताम्भोधौ किं क्षुद्रैः घातकोदकैः। श्री शुक उवाच इति ब्रुवाणावन्योन्यं धर्मजिज्ञासया नृप युयुधाते महावीर्या विन्द्रवृत्तो युधाम्पति आविद्य परिघं वृत्रः क्राश्नाय समरिन्दमः इन्द्राय प्राणिहोद्घोरं वामहस्तेन मारिष स तु वृत्रस्य परिघं करं चाकरभोपमं चिच्छेदयुगपददेवो वज्रेण शतपर्वणा द्रोर्भ्यामुत्कृतमूलाभ्यां बभौ रक्तस्रवोऽसुरः छिन्नपक्षो यथा गोत्रः खादभ्रष्टो वज्रिणा हतः कृत्वा धरां हनुं भूमौ दैत्यौ दिव्युत्तरां हनुं नभो गम्भीरवक्त्रेण लेलिहोल्बाणजिह्वया दंष्ट्राभिः कालकल्पाभिरग्रसन्निव जगत्त्रयम् अतिमात्रमहाकाय पद्भ्यां निर्जरयन् महीं
जग्रास सा समासाद्ये वज्रिणं सहवाहनं महाप्राणो महावीर्यो महासर्पयोद्वीपं वृत्रग्रस्तं तमालक्ष्ये सम्प्रजापतयः सुराः हा कष्टमिति निर्विण्णाश्चुक्रुषुः समहर्षयः निगृह्णोऽप्यसुरेन्द्रेण न ममारोदरं गतः महापुरुषसन्नद्धौ योगमायाबलेन च भित्त्वा वज्रेण तत्कुक्षिं निष्क्रम्य बलभिद्विभुः उच्चकर्त शिरः शत्रोर्गिरिशृङ्गमिवौजसा वज्रस्तु तत्कन्धर्माशु वेगः कृन्तन् समन्तात् परिवर्तमानः न्यपातयत् तावदहर्गणेन यो ज्योतिषामयने वार्तहत्रे तदा चखे दुन्दुभियो विनेदुर्गन्धर्वसिद्धाः संहर्षिसङ्घाः वार्त्रघ्नालिङ्गैस्तमभिष्टुवानां मन्त्रैर्मुदा कुसुमैरभ्यवर्षन् भ्रत्रस्य देहि निष्क्रान्तम् आत्मज्योतिरिन्दम् पश्यतां सर्वलोकानां लोकं सम्पद्यत। बोलो। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठे स्कन्धे भ्रातृवधो नाम 12वां अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 13वां अध्यायः। श्री शुक उवाच वृत्रे हते त्रयो लोका विनाशक्रेण भूरिद सपालाह्या भवन् सद्यो विज्वरा निर्वृतेन्द्रिया देवर्षि पितृभूतानि दैत्या देवानुगाः स्वयं प्रतिजग्मुः स्वधिष्ण्यानि ब्रह्मेशेन्द्रादयस्ततः। श्रीराजोवाच इन्द्रस्यानिर्वृतेर्हेतुं श्रोतुमिच्छामि भो मुने येनासन् सुखिनो देवा हरेर्दुःखं कुतो भवत्। श्रीशुकोवाच वृत्रविक्रम संविघ्नाः सर्वे देवाः सहर्षिभिः तद्वधायार्थयन्निन्द्रं नैच्छद्भीतो बृहद्वधात्। इंद्र उवाच स्त्रीभूजलद्रुमैरेणो विश्वरूपवधोद्भवं विभक्तमनुग्रहणद्भिर्भर्तृहत्यां क्वमर्यहम्। श्रीशुकोवाच ऋषयस्तदुपाकर्ण्य महेन्द्रमिदम् अब्रुवन् याजयिष्यां भद्रं ते हयमेधेन मा इष्म भयेः हयमेधेन पुरुषं परमात्मानमीश्वरं दृष्ट्वा नारायणं देवं मोक्षसेऽपि जगद्वधात्। ब्रह्म हा पितृ हा गुह्नो मातृ हाचार्य हा भगवान् स्वदः स्वादः पुल्कसको वापि शुद्धैरन्यशकीर्तनात् तमश्वमेधेन महामखेन श्रद्धान्वितोष्माभिरनुष्ठितेन हत्वापि सब्रह्मचराचरं त्वं न लिप्यसे किं खल निग्रहेण। श्रीशुकोवाच एवं संचोदितो विप्रैर्मरुत्वा नहन्नद्रिपुं ब्रह्महत्या हते तस्मिन् नाशासाद वृषाकपिं तैन्द्रः स्माशहत तापं निर्वृत्तिर्नामुपाविशत् ह्रीमन्तं वाच्यतं प्राप्तं ह्रीमन्तं वाच्यातां प्राप्तं सुखन्त्यापि नो गुणाः तां ददर्शानुधावन्तीं चाण्डालीमिव रूपिणीं जरया वेपमानाङ्गी यक्ष्मग्रस्तां शृक्पटां विकीर्य पलितान् केशांस् तिष्ठेति भाषिणीं मीनगन्धसुगन्धेन
कुर्वतीं मार्गदूषणं। नभो गतो दिशाः सर्वाः सहस्राक्षो विशाम्पते। प्रागुदीचीं दिशं तूर्णं प्रविष्टो नृपमानसं। स आवशत्पुष्करणालतन्तु न लब्धभोगो यदिहाग्निदूतः। वर्षाणि साहस्रं रक्षितोऽन्तः सचिन्तयन् ब्रह्मवधाद् विमोक्षम्। तावत् त्रिणाकं नहुषा सशास विद्यातपोयोगबलानुभावः। ससम्पदैरैश्वर्यमदान्धबुद्धिः नीतिस्थिरश्चां गतिमिन्द्रियपत्न्या। ततो गतो ब्रह्मगिरोपहूत ऋतम्भरध्याननिवारिताघः। पापस्तु दिग्देवतया हतौजा स्तं नाभ्यभूदविदं विष्णुपत्न्या। तं च ब्रह्मर्षयो भीत्ये हयमेधेन भारत। यथावद्दीक्षयाञ्चक्रुः पुरुषाराधनेन हा। अथेज्यमाने पुरुषे सर्वदेवमयात्मनि। अश्वमेधे महेन्द्रेण वितते ब्रह्मवादिभिः। स वै त्वाष्ट्रवधो भूयान् अपि पापचयो नृप। नीतस्तेनैव शून्याय निहार इव भानुना। सबाजिमेधेन यथोदितेन वितायमानेन मरीचिमिश्रैः। इष्टवाधियज्ञं पुरुषं पुराणम् इन्द्रो महानाशविधूतपापः। इदं महाख्यानं शेषपाप्मनां प्रक्षालनं तीर्थपदानुकीर्तनं। भवत्युच्छ्रयं भक्तजनानुवर्णनं महेन्द्रमोक्षं विजयं मरुत्वतः। पठेयुराख्यानमिदं सदा बुधाः शृण्वन्त्यथो पर्वणि पर्वणीन्द्रियं। धन्यं यशस्यं निखिलाघमोचनं रिपुञ्जयं स्वस्त्यैनं तथायुषम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे इन्द्रविजयो नाम त्रयोदशोऽध्यायः। बोलो वृन्दावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।